जडतां कुरु बुद्धिविकासम् पङ्कज रुचि विमले जय जय हे भगवति सुरभारती तव चरणौ प्रणमामः ललित कलामयि ज्ञानविभामयि पुस्तकधारिणि मतिरासु त्वां नो पदकमले कुण्ठाविषहारिणि जय जय हे भगवति सुरभारती चरण प्रणमामि सुप्रभातम्। धन्यवादः भवत्यै। तर्हि भवतां समेषामपि अद्यतनकक्षायां हार्दं स्वागतम् अस्ति। गतदिवसे वयं यावत् पठितवन्तः ततः अग्रे चलामः। ततः पूर्वम् एकवारं पुनः स्मरणं भवेत् यत् किं किं पठितवन्तः वयं। कः वदिष्यति? कस्यापि स्मरणे अस्ति? लङ् लकार पे और संख्याविशेषणानि पठितवन्तः न? सम्यक्। इतोपि तु प्रायः मन्ये सर्वं जातमेवासीत्। समाप्तिः संख्याविशेषणे तु समाप्तिः अभवत्, केवलं सुभाषितं चलति स्म। इतोपि ये अवशिष्टानि सुभाषितानि यानि सन्ति तानि वयम् अद्य पठिष्यामः। चलतु तर्हि अद्य वयं पठिष्यामः संभावनार्थे विध्यर्थे च विधिलिङ्गलकारः। अत्र संभावनायां यत्र संभावना भवति तत्र अथवा विधि इति यत्ते प्रयोगः भवति कस्य? विधिलिङ्गलकारस्य। तथा च परस्मैपदी धातुः अत्र अस्ति। परस्मैपदी धातूनां लकाररूपाणि पश्यामः, धातुरूपाणि पश्यामः। अत्र आज्ञार्थे इच्छार्थे च, मन्ये आज्ञार्थे इच्छार्थे च स्थाने तदेव भवेत्। उपरि यदस्ति तदेव। संभावनार्थे विध्यर्थे च इति चिन्तयन्तु। अत्र लिङ्गलकारस्य रूपाणि दत्तानि सन्ति। प्रायः नाम लिङ्गलकारस्य चाहिए इत्यर्थे प्रयोगः भवति न? प्रथमपुरुषे, मध्यमपुरुषे, उत्तमपुरुषे च कथं भवति इति तु वयं जानीमः एव। अत्र मन्ये समस्या कस्यापि न स्यात्। केवलं तत्र समस्या अस्ति कुत्र? एकनिमेष किञ्चित् ध्वनि तु मम सम्यक् प्रकारेण गच्छति?
कापि समस्या समागता वर्तते चलतु त्यजतु अनन्तरं द्रक्ष्यामः विषयेऽस्मिन्। तर्हि भूधातोः अत्र रूपाणि सन्ति। अस्य रूपं चलिष्यति भवेत्, भवेतां, भवेयुः, भवेः, भवेतं, भवेत, भवेयं, भवेव, भवेम। अत्र ध्यातव्यः विषयः यथा तत्र आसीत् यत् लङ्लकारे किञ्चित् तादृशमेव अस्ति। तादृशम् एतदर्थं वदामि, नाम यतोहि तत्रापि किम् आसीत् अपठतां न, तु अत्र भवेताम् अस्ति। भवे इत्यनेन भवति। भवेत् यथा अपठत् अभवत् तत्र आसीत्, अत्र अस्ति भवेत्, भवेतां, भवेयुः। किञ्चित् तु परिवर्तनं भवति एव। भवेः, भवेतं, यथा तत्र भवेताम् अभवताम् आसीत् न, अत्र तथैव अस्ति भवेतं। तत्र यथा आसीत् अभवत् तकार हलन्त, मध्यमपुरुषस्य बहुवचने हलन्त न आसीत्, तु तथैव अत्रापि अस्ति न। भवेः, भवेतं, भवेत, भवेयं, भवेव, भवेम। एवं प्रकारेण अत्र दत्तानि सन्ति। तर्हि एकवारं वयम् उच्चारणं कुर्मः। भवन्तः, अहम् एकवारं वदामि, भवन्तः तस्य अनुवाचनं कुर्वन्तु। भवान् भवेत्, भवन्तौ भवेतां, भवन्तः भवेयुः, त्वं भवेः, युवां भवेतं, यूयं भवेत, अहं भवेयम्, आवां भवेव, वयं भवेम। अत्र चिन्तयन्तु, लिख धातुः इति लिखितम् अस्ति न। तर्हि भविष्यति तेनैव एकवारम् अभ्यासं कुर्मः, अनन्तरम् अग्रे चलिष्यामः। भवान् लिखेत्, भवन्तौ लिखेताम्, भवन्तः लिखेयुः, त्वं लिखेः, युवां लिखेतं, यूयं लिखेत, अहं लिखेयम्, आवां लिखेव, आवां लिखेव, वयं लिखेम। अस्तु, अग्रे चलामः। अग्रे अस्ति गमधातुः। यदि कस्यापि स्मरणे अस्ति चेत् वदेत्, अन्यथा नाम स्मरणे अस्ति चेत् द्वितीयमपि किमपि वक्तुं शक्नोति। कः वदिष्यति? वदन्तु, यतोहि अहम् इदानीं तत्र तेन माध्यमेन नास्मि। एकः वदेत् कोऽपि। महोदय, अस्ति महोदय, अहम् अन्यमेव वदतु, सम्यक्।
भवान् वदेत् भवान् वदेत् भवन्तौ वदेतां भवन्तः वदेयुः हम्म त्वं वदेः युवां वदेतं यूयं वदेत अहं वदेम वा अहं तत्र नास्तु द्रष्टुं न शक्नोमि अहं वदेम वदे अहं वदेयम् आवां वदेव वयं वदेम वद धातुः तत्र तस्य रूपाणि एवमेव भवन्ति किन्तु तत्र किमस्ति वद धातौ अत्र भवती किम् उक्तवती अन्ते वदेम अहं वदेयम् आवां वदेव वयं वदेम वदेयं वदेव वदेम आम् समीचीनमेव धन्यवादः अग्रे वद धातुः एव अस्ति अन्यः कः वदिष्यति एकवारं वद धातुः अस्तु वदतु भवती वदेत् भवत्यौ वदेतां भवत्यः वदेयुः त्वं वदेः युवां वदेतं यूयं वदेत् अहं वदेयम् आवां वदेव वयं वदेम चलतु अग्रे अस्ति हस धातुः माधवी महोदय भवान् हसेत् भवन्तौ हसेतां भवन्तः हसेयुः त्वं हसेः युवं हसेतं यूयं हसेत अहं हसेयम् आवां हसेव वयं हसेम रक्षिता महोदय महोदय पठ धातु भवान् पठेत् भवन्तौ पठेतां भवन्तः पठेयुः पठेयुः न महोदय पठ अस्ति ठकारः ख पठयुः ट ठा ठा से ठठेरा ट ठ टीएच समस्या इयमेव अस्ति यत् आङ्ग्ले लिखामः चेत् ठा इत्यस्य कृते टीएच एव था इत्यस्य कृते टीएच एव न तो इयं समस्या ठण्डा पिबन्ति खलु वदतु तदेव त्वं पठेः युवां पठेतं यूयं किं महोदय यूयं पठेत अत्र उक्तवान् आसं न पश्यतु यदि प्रथमपुरुषस्य यथा उक्तवती एकवचनं तथैव भविष्यति मध्यमपुरुष बहुवचनं केवलं तत्र हलन्त न भविष्यति प्रथमपुरुषस्य द्विवचने अस्ति पठेतां मध्यमपुरुषस्य द्विवचने किं भविष्यति पठेतं तत्र यथा आसीत् अपठताम् अत्र अपठतं तथैव अत्र पठेताम् अत्र पठेतम् अहं पठेयम् आवां पठेव वयं पठेम अस्तु चलतु अपर्णा शक्ति महोदय रक्ष धातुः रक्ष धातु तु वक्तव्या आसीत् रक्षिता महोदय अपर्णा महोदय वदतु
भवती रक्षेत, भवत्यो रक्षेताम्, भवत्यः रक्षेयुः, त्वं रक्षे युवां रक्षेतं, यूयं रक्षेत्, अहं रक्षेयम्, आवां रक्षेव, वयं रक्षेम। सम्यक् शोभनम्। अग्रे चलामः। रुदधातुः। रुदधातोः रूपाणि कः वदिष्यति? यः न उक्तवान्। मीना महोदय। आम् महोदय। भवान् रुदेत्, भवन्तौ रुदेताम्, भवन्तः रुदेयुः, त्वं रुदेः, युवां रुदेतं, यूयं रुदेत, अहं रुदेयम्, आवां रुदेव, वयं रुदेम। अत्र गच्छा। महोदय रुद्यात् होगा ना? रुद्यात् तदेव वदामि यत् रुद्यात् महोदयः रुद्यायाताम् रुदादिगणीया अदादिगणीयायां धातुः, अतः अस्य रूपं भिन्नप्रकारेण चलति। चलति। आम् महोदय। सर्वेषां धातूनां तथैव रूपाणि न चलन्ति, किञ्चित् परिवर्तनमपि भवति। आम् महोदय, गणविषये मम ज्ञानं नास्ति। तर्हि अधुना वदतु, दृष्ट्वा एव वदतु। आम् महोदय। भवान् रुद्यात्, भवन्तौ रुद्याताम्, भवन्तः रुद्युः, त्वं रुद्याः, युवां रुद्यातं, यूयं रुद्यात, अहं रुद्याम, अहं रुद्याम्, आवां रुद्याव, वयं रुद्याम। अत्र भवती अहं वदामि किमर्थं भवती सम्यक् कृतवती इति। भवती वदति भवान् रुद्यात्, तर्हि अहं केवलं रुद्याम्। किमर्थम्? अहं किमर्थं रोदिमि? अहं रोदनं न करिष्यामि। न तु एतदर्थम् असम्यक् कृतवती भवती। भवान् तु केवलं क्रोधं करिष्यामि। किं? ताडनं। भवान् तु केवलं क्रोधं अच्छा, क्रोधं। भवती तु जानाति। भवान् हसति, भवान् हासयति अपि। आम्। तदेव। न किमस्ति, द्वितीयशरीरस्य यः पाठ्यक्रमः अस्ति, एषः पाठ्यक्रमः किञ्चित् मह्यं न रोचते। एतदर्थं यतोहि आरम्भे एव सर्वप्रथमं नाम प्रथमदिवसस्य एव यः पाठ्यक्रमः अस्ति सः समीचीनः। द्वितीयदिवसात् परं केवलम् आरम्भे एव रूपाणां स्मरणम्। अरे पूर्वं यदि ददाति अपि एते ददति तदा पूर्वं तु यथा अत्र परस्मैपदी अस्ति, पूर्वं परस्मैपदी धातूनां भवेत्, अनन्तरम् आत्मनेपदी धातूनां। यतोहि प्रायः परस्मैपदी धातूनां पठनं कृतवन्तः, पठितवन्तः न, किन्तु साक्षात् आत्मनेपदीनां रूपाणि एव तु स्मरणे किञ्चित् काठिन्यम्। इतोपि किञ्चित् रुचिकरं स्यात्, तदा पाठने अपि आनन्दः आगच्छति। यथा प्रथमे स्तरे अस्ति, रोचकता अस्ति, यत् किमपि आगच्छति नवीनमेव। अत्र केवलं तस्य पुनः स्मरणं कारणीयम् अथवा स्मरणं कारणीयम्, अतः किञ्चित् नीरसवत् इति प्रतीयते। समयः नास्ति, यतः अन्यथा किमपि अहं परिवर्तनं कर्तुम् इच्छामि, अथवा अस्मिन्नेव चिन्तयामि द्वितीयस्तरस्य किमपि यः अस्ति राष्ट्रीयसंस्कृतसंस्थानस्य द्वितीया दीक्षा अथवा प्रथमा दीक्षा चिन्तयन् अस्मि, यत् तस्य आरम्भं करिष्यामि, मध्ये मध्ये किमपि तद् योजयिष्यामि। अनेन किञ्चित् परिवर्तनं भवति चेत् ये पुरातनीयाः सन्ति, यथा गीता महोदय अस्ति, प्रायः चिन्तयामि यत् पूर्वं ये पठितवन्तः तस्य अपेक्षा किञ्चित् भिन्नं स्यात्, किन्तु शब्दरूपेषु धातुरूपेषु तु किमपि नवीनं न कर्तुं शक्नुमः।
न अन्यत् यत् पाठनं भवति किञ्चित् तत्र शैली परिवर्तनम् अथवा अन्यत् किमपि परिवर्तनम् एवमेव कर्तुं शक्नुमः, न तु तत्र धातुरूपेषु, अतः अत्र तु अशक्तः। चलतु, भी धातुः सर्वत्र भवान् एव, भवती नास्ति यः निर्मितवान्, किं वदामि तमहम्। प्रायः पुरुषाः एव भीताः भवन्ति, किम् इडामले? अग्रे वदिष्यति गिरिराज दास महोदय, भी धातुः। भवान् विभियात्, भवन्तो विभियातां, भवन्तः विभियुः, तं विभियाः, युवां विभियातं, यूयं विभियातम्, अहं विभियाम्, आवां विभियाव, वयं विभियाम। नमो नमः। सम्यक्, बहु शोभनम्। अग्रे अस्ति दादाने धातुः। तर्हि पीयूष महोदय कः अस्ति? पठिष्यति? ये श्रोतारूपेण आगच्छन्ति न, ते कृपया तेपि किमपि वदन्तु, यतोहि यत्र तु प्रसादः अपि न लभते कि कक्षायाः परं प्रसादं प्राप्य गमिष्यन्ति, अतः किमपि उक्त्वा गच्छन्तु। स्वाति महोदय उक्तवती? न महोदय। तर्हि इदानीं वदतु दादाने धातुः। भवती दद्येत्, दद्येत्, दद्यात्, दद्यात्, अथवा कस्य स्मरणे अस्ति? एतद् रूपं कः स्मरणं कृतवान् अस्ति? भवत्यौ दद्यातां, भवत्यः दद्येयुः, दद्युः, त्वं दद्युः, दद्युः। पुनः एकवारम् आरम्भात् पठतु भवती, आरम्भात् पठतु। भवती दद्यात्, भवत्यौ दद्यातां, भवत्यः दद्युः, त्वं दद्ये, दद्याः, युवां दद्यातं, यूयं दद्यात्, अहं दद्येयम्। अरे सर्वमपि आरम्भे चिन्तयतु, दद्यात् अस्ति, तर्हि दद्येयं कथं भविष्यति? यथा रुद् धातुः तथैव दा धातुः इत्यस्यपि रूपं चलति। आवां दद्याव, वयं दद्याम। क्षम्यताम्। चिन्ता मास्तु। गायत्री महोदय, अथवा न का अस्ति? गीता महोदय अस्ति? आं महोदय। भवती पाठयतु, अन्ये पठिष्यन्ति। एकवारम् अस्य वाचनं भवेत् अनेन, यतोहि एषा धातु किञ्चित् अन्येषामपेक्षा भिन्ना अस्ति न, अतः एकवारं भवती पाठयतु, अन्ये अनुवाचनं कुर्वन्तु। आं महोदय। दीङ्लकारः दा धातु। भवती दद्यात्, भवती दद्यात्, दद्यात्, भवत्यो, भवत्यौ दद्यातां, भवत्यौ दद्यातां, भवत्यः दद्युः, भवत्यः दद्युः, त्वां दद्याः, त्वां त्वां न त्वं, त्वं दद्याः, दद्याः, युवां दद्यातं, युवां दद्यातां, दद्यातं,
यूयं दद्यात् यूयं दद्यात् अहं दद्याम् अहं दद्याम् आवां दद्याव आवां दद्याव वयं दद्याम वयं दद्याम दद्यामः न दद्याम। एवमेव भवतां प्रशिक्षणमपि भविष्यति, शिक्षक प्रशिक्षणं न। ये पुरातनीयाः सन्ति तेषां प्रशिक्षणं, नवीनानां तु पाठनम् अभ्यासः। चलतु अग्रे चलिष्यामः। लिख धातुः प्रायः पठितवन्तः, तथापि यः न पठितवान् एकवारमपि हस्तम् उत्थापयेत्। अर्पिता मण्डल, अद्य कथामेव श्रोष्यति वा? आं महोदय। एषा वदति आं महोदय। वदतु, लिखधातोः रूपाणि पठतु। भवान् लिखेत, भवन्तौ लिखेतां, भवन्तः लिखेयुः, त्वं यूयं त, अहं लिखेयम्, आवां लिखेव, वयं लिखेम। सम्यक्, शोभनम्, उत्तमम्। एतस्मिन् सन्दर्भे एकां महोदय अत्र कोऽपि ट्रिक् अस्ति वा? किम्? स्मर्तुं यथा कुत्रचित् ए मात्रा आगच्छति अत्र, यथा अत्र, अनन्तरं कुत्रचित् आ मात्रा आगच्छति, दद्यात् वा रुद्यात्। हा, तु तत्र भिन्नगणीयाः धातवः सन्ति न, भिन्नगणीयाः, तेषां याः धातवः मुख्यरूपेण सन्ति तानेव दृष्ट्वा कोशेषु धातुरूपेषु तत्र पृथक् करोतु। एकस्य रूपस्य स्मरणं करोति, अनन्तरम् इसी प्रकार से यथा दा धातुः अस्ति तथैव रुद धातुः अथवा अन्याः याः का अपि धातवः सन्ति तासां विवरणम् एकस्मिन्, यथा लिखन्ति न, रामः, राम इति शब्दवत्, बालक, मोहन, सोहन न इत्यादीनां रूपाणि चलिष्यन्ति। तु तथैव अत्रापि कर्तुं शक्नुमः। इयमेव। किन्तु अधुना पर्यन्तं पश्यामः चेत् पाठ्यक्रमे कुत्रापि वयं तु न दृष्टवन्तः कः धातु कस्मिन् गणे आगच्छति, तर्हि कथं ज्ञास्यामः? तो धातूनां गणविषये इच्छति चेत् भवती डाउनलोड करोतु, एक अथवा सर्वेपि भवन्तः अष्टाध्यायी.com इति अस्ति एकम् ऐप्। तत्र धातुरूपाणि, शब्दरूपाणि, इतोपि कोशः, बहु किमपि दत्तमस्ति। अष्टाध्याय्याः पारायणम्, इतोपि तस्य पारायणमस्ति, अमरकोशस्य पारायणम्, अन्यानि बहूनि उपयोगीनि सन्ति एकस्मिन् ऐप् जालपुटे एव न। तत्र अथवा ऐप् न इच्छन्ति तर्हि गूगल मध्ये अपि अस्ति अष्टाध्यायी.com। अष्टाध्यायी में इसमें तो बहुत सारे हैं, पाणिनि, संस्कृत, यदि भवती पाणिनि अष्टाध्यायी, संस्कृत अष्टाध्यायी ऐसा है। तत्र भवती यदा लिखिष्यति ASHTADHYAYI.com तदा यत् उपरि आगमिष्यति पीतवर्णीयः तत्र किमपि ज्योतिषवत् तत्र अङ्कादिकं भविष्यति, तस्मिन् एकः ऋषिवत् उपविष्टः अस्ति, तदेव अस्ति। हाँ, ये तो है। हाँ, तु तदेव अस्ति। तत्र तस्मै पाणिनये नमः इति कृत्वा आगमिष्यति प्रथमं पृष्ठं न। तत्र सूत्रपाठ, धातुपाठ, शब्दपाठः, कोशान्वेषणं, कोर्सेज, यूट्यूब इत्यादिकं तत्र बहु किमपि विकल्पाः सन्ति। प्रत्याहारावली न, उडादिपाठः, लिङ्गानुशासनं, पाणिनीयशिक्षा, फिटसूत्राणि, अमरकोशः, इतोपि तस्य वैयाकरण, बालमनोरमा, तत्त्वबोधिनी, प्रौढमनोरमा, लघुशब्देन्दुशेखर इत्यादि। नाम तत्र अष्टाध्याय्याः मुख्यरूपेण
व्याख्याः अत्र दत्ताः सन्ति, व्याख्यानानि सन्ति न, अतः तदपि द्रष्टुं शक्नुवन्ति। यदा अहं प्रश्नानां निर्माणं करोमि अथवा यदि कापि समस्या भवति तदा अस्य उपयोगं करोमि। सम्यक् एव अस्ति, अतः भवन्तः अस्य उपयोगं कर्तुं शक्नुवन्ति। अस्तु, तर्हि अनेन धातुपाठं शब्दपाठं वा द्रष्टुं शक्नुवन्ति भवन्तः। अत्र ह्यः रमा महोदया उक्तवती आसीत् सुभाषितं श्रावयितुम्। महोदय अहमेव एकनिमिषम्। अद्य किमपि कोऽपि श्रावयन्तु। अहं वदामि भवती चिन्ता नास्ति, तावत् अहं वदामि यत् अन्ये सर्वे ये सन्ति अद्य किमपि श्रावयन्तु, किमपि न किमपि। कथां नाम अनेन ज्ञानं भविष्यति भवतां का गतिः अस्ति, पठन्ति अथवा केवलम् अत्र प्रथमे नार्जितः विद्या, द्वितीये नार्जितं धनं, तृतीये नार्जितं पुण्यं, चतुर्थे किं करिष्यति। किम् अर्थं किम् इत्युक्ते कोऽपि मनुष्यस्य जन्मः चतुर्भागः भवति चेत् प्रथमभागं वयं विद्या सम्पादनं करणीयं, द्वितीयभागं धनं सम्पादनीयं, तृतीयभागं पुण्यार्थम् अस्माकं जीवनं यापनं करणीयम्। एतत् त्रीणि कर्माणि वयं न कुर्मः चेत् चतुर्थभागे किं करिष्यति, किं कर्तुं शक्यते इति श्लोकस्य अर्थः। प्रथमे नास्ति विद्या, द्वितीये नास्ति धनं। नास्ति इति न भवति, तत्र प्रथमे नार्जिता विद्या, प्रथमे नार्जिता विद्या, द्वितीये नार्जितं धनं, तृतीये नार्जितं पुण्यं, चतुर्थे किं करिष्यति। सम्यक्। तु अत्र वदति प्रथमे नार्जिता विद्या। अत्र अस्माकं शास्त्रेषु चत्वारः आश्रमाः वर्णिताः। तु सर्वप्रथमं ब्रह्मचर्याश्रमः, ततः परं गृहस्थाश्रमः, ततः परं वानप्रस्थाश्रमः, ततः परं सन्न्यासाश्रमः। तु तत्र वर्णितमस्ति यत् पूर्वं तु आसीत् 100 वर्षाणि जनाः जीवन्ति स्म। तु तदनुगुणमेव तेषां जीवनं भवति स्म। तु तदनुगुणमेव तत्र 25 वर्षाणां विभागं कृत्वा उक्तवन्तः यत् 25 वर्षं यावत् वेदादिकानाम् अध्ययनं करिष्यन्ति, ततः परं गृहस्थाश्रमे प्रवेशः 50 वर्षपर्यन्तं, ततः परं किञ्चित् गृहात् दूरं गत्वा नाम भगवतः चिन्तने स्मरणे रताः भवन्ति स्म। तु वानप्रस्थाश्रमः भवति। अन्ते सन्न्यासाश्रमः, नाम गृहात् सन्न्यासं स्वीकृत्य तदा वानप्रस्थे तु गृहात् सम्बन्धः भवति स्म न, किन्तु दूरे भवन्ति स्म। किन्तु सन्न्यासाश्रमे गृहात् सम्बन्धः न भवति स्म, नाम ते तीर्थाटनं देशाटनम् इत्यादिकं कुर्वन्ति स्म। तु एतत् अभवत् एषा वार्ता न। तु तदेव वदति प्रथमे नार्जिता विद्या। किन्तु भवती प्रयासं करोति यत् श्लोकरूपेण एतत् अनुष्टुप् छन्दसः एकः नाम अस्ति, एकं नाम अस्ति श्लोक। तर्हि श्लोकमाध्यमेन भवती तत्र किञ्चित् सम्यक् प्रकारेण श्रावयतु न, अथवा श्रावयतु इत्युक्ते अग्रे प्रयासं करोति यत् तथा भवेत्। प्रथमे नार्जिता विद्या, द्वितीये नार्जितं धनं,
तृतीयेनार्जितं पुण्यं चतुर्थे किं करिष्यति। चलतु अन्यः कः अनन्तरं श्रावयिष्यति? इडामले। अद्य अस्माकं सुभाषितं सत्रं चलतु। पठनं तु प्रतिदिनं कुर्वन्ति। हाँ श्रावयतु। कुत्रापि गन्तुम् इच्छति वा? नहीं सुना के जल्दी भागे हम, एवं विचारः तु नास्ति। तर्हि सम्यक् प्रकारेण श्रावयतु। अथ किम् अर्थं वदिष्यति तद्? किमपि कार्यं किमपि मनोर्थं न सार्थकं भवति। यस्य प्रकारेण सिद्धस्य सिंहस्य मुखे स्वयमेव मृगः न प्रविशन्ति, मृगाः न प्रविशन्ति, तादृशी एव केवलं पूज्यमात्रेव किमपि न सार्थकं भवति। वाह शोभनं, बहु सम्यक्, भवती बहु किमपि जानाति। अत्र उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः। उद्यमेन नाम तत्र कार्यकरणेन अथवा उद्योगं कृत्वैव, इत्युक्ते कर्म कृत्वा एव कार्याणि सिद्ध्यन्ति। नाम केवलं भजनं करोति, प्रभु रक्षां करोतु अथवा कार्यस्य सिद्धिं करोतु, तो यावत् पर्यन्तं तस्मिन् संलग्नः न भविष्यति, कार्यप्रयत्ने संलग्नः न भविष्यति, तावत् पर्यन्तं किमपि न भविष्यति। अतः प्रभोः स्मरणमेव पर्याप्तं नास्ति। अद्य अवकाशः तु नासीत्, कोऽपि यत्र द्रष्टुं न आगतवान् अस्माकं परीक्षणं निरीक्षणं कर्तुं, न जाने, अथवा निरीक्षकाः अद्य श्रान्ताः शयानाः सन्ति। चलन्तु। तु उद्यमेन हि सिद्ध्यन्ति कार्याणि न हि मनोरथैः। न तु कार्याणि कृत्वा एव वयं तत्र सिद्धिं प्राप्नुमः, नाम कार्यसिद्धिं प्राप्नुमः, फलं प्राप्नुमः। न तु मनोरथैः, न तु मनसि सङ्कल्पं धृत्वैव, केवलं सङ्कल्पकरणेनैव कार्यं न भवति, तस्मिन् संलग्नता अपि आवश्यकी। उदाहरणं ददति यत् यथा न हि सुप्तस्य सिंहस्य, यदा कोऽपि सिंहः अस्ति, सः शयानः अस्ति, शयनं करोति, तर्हि तस्मिन् मृगः यः अस्ति स्वयमेव न आगच्छति, सः प्रयत्नं करोति, तदा एव आगच्छति, फलं प्राप्नोति। चलतु। कुमारी मीना मिस्त्री महोदय। महोदय, दानं भोगो नाशस्तिस्रो गतयो भवन्ति वित्तस्य, यो न ददाति न भुङ्क्ते तस्य तृतीया गतिर्भवति। तर्हि एतस्य सुभाषितस्य अर्थं किं? दानं, भोगं तथा च नाशम्, एते त्रयः गतयः भवन्ति। वित्तस्य इत्युक्ते धनस्य। तर्हि प्रथमं गति किं? दानं। वयं यदा दानं कुर्मः चेत् अस्माकं समीपे यत् धनम् अस्ति तत् अन्यत् समीपे गच्छति। अनन्तरं भोग इत्युक्ते, भोग नाम किं? वयं तस्य उपयोगं कुर्मः।
यद् धनम् अस्माकं समीपे अस्ति तस्य वयम् उपयोगं कुर्मः। अनन्तरं यदा वयं दानमपि न कुर्मः, भोगमपि न कुर्मः, अर्थात् नाम उपयोगम् अपि न कुर्मः, तस्य तृतीया गतिर्भवति। एतत् सारः। दानस्य त्रिविधाः तत्र भेदाः भवन्ति। गतिः नाम गमनागमनं करोति धनं न, कस्मै अपि ददाति सः अन्यस्मै ददाति, एवमेव। अथवा अन्यस्मात् स्वीकुर्मः पुनः अन्यस्मै दद्मः। तु गतिः नाशः। इतोपि तृतीया का अस्ति दानस्य नाश न तु दानं भोगो नाशस्तिस्रो। भोगः नाम तत्र तस्य उपयोगं कुर्मः। धनं तु अस्ति केचन, किन्तु उपयोगमेव न कुर्वन्ति न। तत्र अस्ति चेत् सम्यक् उपयोगं करोतु, स्वस्य कृते अपि अन्यस्मै अपि न ददातु। अन्यथा तृतीया या गतिः अस्ति नाशः, तस्य नाशः भविष्यति। उपयोगं न करोति, आ गए रेड करने वाले न, प्राप्तवान 5 कोटि रूप्यकाणि स्वीकृत्य सः गतवान्, अथवा यावत् आसीत् धनं। तो तृतीया एव गतिः। अथवा चौराः चौरकार्यं कृत्वा गतवन्तः, तर्हि तस्य लाभः नास्ति, न तु स्वस्य उपयोगाय अभवत् न तु अन्यस्य तु। अतः मूलरूपेण यत् आरम्भे अस्ति तस्य उपयोगं कुर्मः, उपभोगं कुर्मः, तथा च तस्य नाम गति इत्युक्ते आवागमनं, कस्मात् स्वीकृत्य कस्मैपि दद्मः, तु तस्मिन्नेव उपभोगः अपि भवति। चलतु अग्रे कः वदिष्यति? माधवी महोदय। महोदय, अत्र एकम् उदाहरणं दद्मः चेत् किमस्ति, यदि वयं किमपि आनयामः, क्रीणामः, इत्युक्ते किं नाम अवलेहं, चिन्तयतु अवलेहं। यदि वयम् आपणतः अवलेहं क्रीणामः, अनन्तरं कुत्रचित् गमनम् अस्ति 1 मासपर्यन्तं, तदा वयं किं कुर्मः? तद् अवलेहं कस्यचित् दद्मः, इत्युक्ते वयं जानीमः 1 मासपर्यन्तं वयं तु गृहं न प्राप्स्यामः चेत् तस्य अवलेहस्य नाश भविष्यति। तदा वयं दानं कुर्मः, कस्यचित् दद्मः। अनन्तरं न दातुम् इच्छामः चेत् वयमेव तस्य उपयोगं कुर्मः, तदपि न अवलेहस्य नाश एव भविष्यति न। सम्यक् पश्यन्तु, गृहिण्या कथं विचाराः आगच्छन्ति गृहिणीनां न। उत्तमम् उदाहरणमेव दत्तवती भवती। अन्यथा किं भविष्यति? अवलेहस्य द्वितीयः किन्तु विकल्पः समीचीनः अहं पश्यामि यत् अधिकाधिकं भक्षणं किन्तु अवलेहस्य कथम् एतावत् भक्षणं भवति? मार्गे वयं रेलयानेन गच्छामः चेत् किञ्चित् तत्र अन्यस्मैपि दद्मः, स्वीकरोतु अवलेहम्। चलतु अग्रे वदिष्यति गायत्री महोदय। अवलेह इत्युक्ते अचार, चटनी, अवलेहः। तत्र एक शब्द अस्ति महोदय, गुरुदेव, अवलेहना। किम्? अवहेलना, क्षम्यताम्, अवहेलना, अवलेह भिन्न विषय। सुभाषितम्। प्रतिपरिचयादवज्ञा सन्ततगमनादनादरो भवति, मलये भिल्लपुरन्द्री चन्दनतरुकाशणम् इन्धनं कुरुते। प्रयासं करोमि संस्कृते वदामि।
अथ अतिपरिचयात् अतः वयं संस्कृत में नहीं जमेगा। एक बार हिन्द्यां अगर वदतु, हिंदी में बताऊं? अनन्तरं संस्कृते प्रयासं करोतु। अतिपरिचय हम्म, अस्तु। अतिपरिचयाद अवज्ञा, जैसे अतिपरिचयाद अवज्ञा, हम्म, अतिपरिचय जैसे हो जाता है किसी के साथ बहुत घनिष्ठता संबंध हो जाते हैं, तो आपका जो पूर्व में जो आदर हुआ करता था जब आप कभी कभी जाते थे किसी के घर, तो वो थोड़ा कम हो जाता है, क्योंकि अभी ऐसा हो गया कि आप हमेशा ही जाने लगे हैं। तो ये सहज दया आपका मतलब अनादर भी हो सकता है, कभी कभी आपको वो भी सुनना पड़ेगा। जैसे बोलते हैं हमेशा जाने से आपका आदर जो है वो कम हो जाता है किसी के साथ बहुत ज्यादा घनिष्ठता करने से। जैसे पर्याप्त मात्रा में अगर उपलब्धि हो तो उसकी कीमत जो है वो कम हो जाती है। जैसे मलय पर्वत पे जो भिल्ल लोगों की जो ट्राइब है, उनकी जो स्त्रियां होती है, जो स्त्री होती है घर में, उनकी जो महिलाएं होती है, वो चंदन, वहां पे मलय पर्वत पे चंदन के बहुत ज्यादा पेड़ है, तो वो चंदन की लकड़ी को ईंधन के जैसा उपयोग में लाते हैं, क्योंकि वो पर्याप्त मात्रा बहुत ज्यादा है वहां पर, उनको उसकी कीमत नहीं रही, तो उसी को वो लकड़ी ईंधन करके यूज करते हैं। कहना ये चाह रहे हैं कि आप किसी के साथ भी अगर किसी के घर भी जाना हो तो थोड़ा ज्ञातवान् भवती किं वक्तुमिच्छति? हाँ। इदानीं पत्न्याः नाम पुत्र्याः यः पतिः भवति, यदि वारं वारं स्वसुरालं गच्छति तर्हि तस्य तथा सम्माननं न भविष्यति यथा पूर्वं भवति, न? अतः महोदय निर्देशं करोति यत् वारं वारं ये महोदय, किं वदति? महोदय, महोदय, तो यदि वारं वारं गच्छति चेत् पूर्वं तु तत्र सम्माननं करिष्यन्ति, आगच्छतु, सम्यक् तत्र शय्या तस्य उपरि न सर्वमपि संस्थाप्य व्यवस्था भविष्यति। किन्तु प्रतिमासं गच्छन्ति चेत् अनन्तरं ये भविष्यन्ति तत्रैव भविष्यन्ति। भवान् एव गत्वा तत्र शय्यां स्वीकृत्य आगत्य उपविशतु, न? तु सामान्यतः सर्वत्र भवति, वारं वारं कोऽपि न इच्छति कुत्रापि, आह्वयति अपि तथापि कोऽपि न गच्छति, तदा बहुदिवसेभ्यः परं गच्छति चेत् तस्य मानाधिकः भवति, अथवा परिचयकारणात् किम् एतत् अभवत्। द्वितीयम् अवज्ञा अपि भवति, यतोहि बहुपरिचितः भवति कोऽपि, न? यदि तस्मिन् प्रीतिः भवति, स्नेहः भवति, तदा यत्किमपि वक्तुं शक्नोति, न? यत्किमपि तदा, किन्तु ज्येष्ठः श्रेष्ठः अथवा कस्मादपि अस्ति सम्बन्धः, तर्हि तस्मिन् हानिः भवति, अधिकः सम्बन्धः भवति, यतोहि मित्रं तु नास्ति। अतः अवज्ञायाः तु कारणं भवितुमेव शक्यते। उदाहरणं तु सम्यक् एव उक्तवती। चलतु, इडामले किमपि वक्तुम् इच्छति? अहं महोदय, अहं गायत्री भगिनी, गायत्री भगिनी, एषः सुभाषितः मया प्रेषयतु कृपया। धन्यवादः। अस्तु अस्तु अस्तु। अस्तु, तावत् अर्पिता मंडल कथम चैट तो नहीं है, चल रहा है। किम्? अस्तु, उद्घाटयामि। वदामि यत् वदतु। श्रावयामि वा? श्रावयतु शीघ्रं। वेदमन्त्रः श्रावणं न केवलं सुभाषितम्। इदानीं सुभाषितं वेदमन्त्राणाम् अपि अन्यस्मिन् कस्मिन् दिवसे करिष्यामः। अस्तु, सुभाषितम्। नक्षत्रभूषणं चन्द्र नारीणां भूषणं पतिः विद्या सर्वस्य भूषणम्। एतस्य सुभाषितस्य अर्थः एवम् अस्ति, आकाशे बहूनि नक्षत्राणि सन्ति, तेषु नक्षत्रेषु अहङ्कारः
चन्द्रः अस्ति नारीणामोल्लासः तेषां पतिः पृथिव्याम् अलङ्कारतुल्यः निपाः अस्ति परन्तु विद्या सर्वस्व अलङ्कारः अस्ति एवं धनमस्ति यत् धनं चोरेण न कृतम् एतद् धनं ददाति चेत् पक्षं जायते अतः विद्या सर्वेषाम् अलङ्काराणां श्रेष्ठा अस्ति धन्यवादः योगनं भवत्याः तु व्याख्यायाः आवश्यकता नास्ति भवती सम्यक् व्याख्यां कृतवती उत्तमम् हा माधवी महोदय काव्यशास्त्रविनोदेन कालो गच्छति मतां व्यसनेन मोक्षाणां प्रयास यथेन वा भावार्थ भी बताऊं भावार्थ भी बताऊं हा किमर्थं न सर्वे वदन्ति चेत् भवती अपि वदतु अनेनैव तु ज्ञानं भविष्यति यत् भवत्याः भाषा कीदृशी अस्ति न भाषायां भवती प्रयत्नं करो अनेन किं भवति यदा कोऽपि वदति चलो 2 मिनट अंग्रेजी में बोल के बताओ तदा तदा किं भवति साक्षात् तदा प्रेशर भवति न दबाव तस्मात् वक्तुं प्रयत्नं करोति अन्यथा प्रयत्नं कोऽपि न करोति बुद्धिमान जनानां समयः काव्यशास्त्रस्य अध्ययनस्य व्यतीतं भवति किन्तु मूर्खाणां समयः व्यसनेन वा निद्रया वा कलहेन व्यर्थमेव गच्छति अस्तु समीचीनम् उत्तमम् अग्रे प्रदीप महोदय अद्य किमपि न उक्तवान् किम् अभवत् ध्वनिः मम गच्छति प्रदीप महोदयस्य पार्श्वे मम प्रकृतिः सम्यक् नास्ति आचार्य ओ अस्तु स्वास्थ्यं समीचीनम् अस्तु तनीश मोदी महोदय जी महोदय एकं सुभाषितं सार्थं श्रावयन्तु सुभाषितम के लिए अभी तैयार नहीं है ना गूगल मध्ये पश्यतु तावत् ज्योत्सना गीता महोदय श्रावयतु भवती महोदय तैयार सुनाना सभी को है सभी से सुन के जाएंगे हम अब चाहे आधा घंटा लगाइए और अहम अस्मि महोदय महोदय अहं प्रयासं करोमि ददाति प्रतिगृह्णाति गुह्यम् आख्यति पृच्छति भुङ्गते भोजयते चैव षड्विध प्रीतिलक्षणम् मित्रस्य षड्विध प्रकारेण लक्षणम् अत्र दत्ताः ददाति प्रतिगृह्णाति मित्रं मित्रस्य कृते ददाति अपि गृह्णाति यानी लेता भी है और देता भी है गुह्यम आख्यति पृच्छति यानी गूढ़ बातें जो है वो उससे सुनता भी है और उनको मित्र के साथ शेयर भी करता है भुंगते भोजयते चेप उनके घर खाता है और मित्र भी सामने वाले दूसरे मित्र के घर वो भी जाके एक दूसरे के घर खाना खाते हैं ये 6 प्रकार के मित्र के लक्षण होते हैं यः भोजनं न करोति सः मित्रं नास्ति नहीं ऐसा नहीं है महोदय पर भुंगते भोजयते चैव ये जो 6 लक्षण है वो यानी मित्रता जो अच्छी मित्रता है यदि कोऽपि सम्यक् मित्रम् अस्ति किन्तु न भोजयति तर्हि
अरे महोदय, इतनी कनिष्ठ मित्रता नहीं है। सम्यक् शोभन। कनिष्ठ मित्र जो होते हैं, केचन केचन तु एवं भवति, मम मित्राणि सन्ति यद् धनं स्वीकुर्वन्ति अथवा किमपि वदन्ति, चलिए आपको मैं खिलाता हूँ, हमसे खाएंगे, पता चला कि 100 रुपए का 200 को खर्चा करो, स्वयं 50 रुपए में 5 लोगों को चाय पिला के संतुष्ट करवा देंगे। केचन एवं अपि भवन्ति। न? अस्मिन् बारे यदा अहं प्रयागराजात् आगतवान् तदा मम अकौण्ट् मध्ये 1,000 एवं किमपि आसीत्, तावदेव। किञ्चित् नाम कैश् आसीत् धनं, किन्तु आन्लैन् मध्ये 1,000 एव। तदा छात्रावासस्य अनुजान् स्वीकृत्य आगतवान्, तु ते आगतवन्तः 6 अथवा 7 कनिष्ठाः आगतवन्तः अनुजाः। अनन्तरं मम 3 मित्राणि अहम् आहत्य सम्भवतः 10 जनाः अभवन्। तु 1,000 रूप्यकाणां व्ययं जातम्। अहं चिन्तयामि मम छात्रावासस्य ये अधिकारिणः सन्ति तेपि आगच्छन्ति, तथापि ते एतावत् केवलं ते चायं पाययन्ति, इतोपि तत्र बन्दमक्खन् इति प्रसिद्धमस्ति अस्माकं वरिष्ठजनानाम् अल्पाहारार्थं। तु तत् नाम 15 रूप्यकेषु अथवा 20 रूप्यकेषु सर्वं भवति। किन्तु मम भवति यथा इच्छन्ति तत् खादन्तु। तु भवति धनं भवेत् यावत् अस्ति। मम माता अपि वदति, भवान् बहु धनव्ययं करोति, यावत् अस्ति तावत् भवेत्। नाम स्वयमेव एकाकी तु न खादामि, इच्छा न भवति, किन्तु यदि मित्रम् अस्ति चेत् तदा तु व्ययं करोमि। एवं न पश्यामि यत् सः व्ययं करोति वा न करोति। तु तस्मात् अस्ति यत् यत्र कुत्रापि गच्छामि सर्वे इच्छन्ति यत् महोदय आगच्छतु, मिलतु, किन्तु समयः एव न भवति, तदा रुष्टाः अपि भवन्ति। ज्योत्स्ना महोदय, भवती श्रावयतु। आचार्य, मैं एक बोलता हूँ। अभिदानीं ज्योत्स्ना महोदयः याः नाम स्वीकृतवान्, ततः परं भवान्। महोदय नमो नमः। गते शोको न कर्तव्यो, भविष्यं नैव चिन्तयेत्, वर्तमानेन कालेन वर्तयन्ति विचक्षणाः। वर्तयन्ति विचक्षणाः। पुनः चतुर्थस्य चरणस्य वाक्यं वदतु। चतुर्थचरणस्य वाक्यं। गते शोको न कर्तव्यो, भविष्यं नैव चिन्तयेत्, भवितव्यं न कालेन भवितव्यं न चिन्तयेत्, वर्तमानेन कालेन वर्तयन्ति विचक्षणाः। वर्तयन्ति स्थाने किमपि अन्यमस्ति। वर्तमानेन कालेन तदेव तु स्मरामि। चलतु, तावत् अर्थं श्रावयतु तावत्। आमाम्। गते दिने यदि कोऽपि दुःखम् आसीत्, दुःखस्य अनुभवम् अस्माकं कृते आसीत्, तर्हि तद् चिन्तयित्वा अद्य दिने किमपि कार्यं न करोतु। भविष्यमपि न भविष्ये किं भविष्यति, भविष्यकाले किं भविष्यति तदेव न चिन्तयतु। ये विचक्षणाः सन्ति, विचक्षणाः इत्युक्ते ये जनाः सम्यक् रीत्या चिन्तनं कुर्वन्ति, ते गतदिनस्य अथवा भविष्यत्कालस्य चिन्तनं विचारं न कुर्वन्ति, परन्तु अद्य वर्तमानेन कालेन अद्य किं सम्यक् अस्ति इति एव
विचारं ते कुर्वन्ति। तत्र किमस्ति, गते शोको न कर्तव्यो। यः गतः, यः अद्य अतीतः अथवा श्वः अतीतः अथवा पूर्वं, न बहु पूर्वं, समस्या नास्ति। यद् गतं यत् अतीतं तस्मिन् विषये चिन्तनं न करणीयं, शोकः न करणीयः। भविष्ये किं भविष्यति तस्मिन् सन्दर्भेऽपि न चिन्तनीयं। तर्हि कदा कस्मिन् सन्दर्भे चिन्तनीयं? वर्तमानकालविषये। वर्तमानं सम्यक् भविष्यति चेत् भविष्ये अपि सम्यक् एव भविष्यति न? इदानीं वदिष्यति प्रदीप महोदय। प्रदीप महोदयात् परं तनीश मोदी महोदय। प्रियवाक्य प्रदानेन सर्वे तुष्यन्ति जन्तवः, तस्मात् तथैव वक्तव्यं वचने का दरिद्रता। सर्वे जनाः प्रिय संभाषणेन तुष्यन्ति, तस्मात् सदैव प्रिय वक्तव्यं प्रिय वाक्य वक्तव्यं वचने दरिद्रता न दृश्यति। तत्तु बहु प्रसिद्धं। वचने का दरिद्रता, बहवः वदन्ति बोलने में क्या है, हाँ बोल दो। वचने का दरिद्रता। हाँ, किन्तु दरिद्रता तु न स्यात्, किन्तु एवमपि न वक्तव्यं यत् उक्तवान् अस्तु सहस्रं दास्यामि, किन्तु अनन्तरं एकशतमपि न ददाति। वचने तु दरिद्रतां न कृतवान्, किन्तु दानं न ददाति यदा आवश्यकता भवति। चलतु, डॉक्टर तनीश मोदी महोदय। जी महोदय। आशानां मनुष्याणां काचित् आश्चर्य श्रृंखला यया बद्धा तदा वन्ति मुक्ता तिष्ठन्ति पंगुवत्। महोदय, भवान् किमपि खादति अपि वा? या पानी पिबति। ओ, पानी पिबति भवान्? ज्ञातवान् अहम्। आशा एक विचित्र प्रकार की जंजीर है जिससे बंधा हुआ आदमी सदा दौड़ता रहता है। इच्छाओं की पूर्ति के लिए वो हमेशा उनके पीछे भागता रहता है, परंतु उन बीड़ियों से जो मुक्त होता है, लंगड़ा जैसा एक स्थान पर निश्चल या स्थिर खड़ा होता है। इससे यह मतलब नहीं है कि बिना पैरों के जैसे निश्चल होता है। आशा की डोरी से बंधा हुआ न खड़ा हो पाता है और संपूर्ण जीवन में गाड़ी वाले घोड़े के समान दौड़ता रहता है। महोदय, लेकिन जो भवान् हिन्द्यां वदति, अहं न अवगच्छामि। भवान् स्वः एतस्य सज्जतां कृत्वा संस्कृतभाषायाम् अर्थं वदतु। न, शुद्धं वा समस्या नास्ति, किन्तु प्रयासं करोतु यत् संस्कृते अर्थः भवेत्। न कुछ नहीं तो सब में अनुस्वार विसर्ग, जहां मन हो अनुस्वार जोड़ दीजिए, जहां मन हो विसर्ग जोड़ दीजिए ना। प्रायः मध्ये मध्ये तथैव तु भवति। तो अतः तथा प्रयासं करोतु। अस्तु, अन्यः कः अवशिष्टः यः न उक्तवान्? अपर्णा शक्ति महोदय अन्तिम रूपेण वदिष्यति। अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुर्विद्या यशोबलम्। ये जना सदैव प्रणमति, सदैव अभिवादनं करोति, ये जना नित्यं वृद्धजना सेवां करोति, अस्मिन् अयं प्रकारेण मनुष्याणां चत्वारि गुणा वर्धन्ते, आयु विद्या यश बलं च। सम्यक्, शोभनम्। अत्र किमस्ति, भवतां भीतिः न स्यात्। यत् हिन्द्यां वदिष्यामि चेत् दोषः भविष्यति। इदानीमपि अहं वदामि तर्हि दोषः भवति एव। तर्हि किम् अहं चिन्तयामि, न वदिष्यामि। तस्मिन् विश्वासः भवेत्, शुद्धं वा विश्वासः भवेत् यत् अहं शुद्धमेव वदामि, अथवा अन्ये सर्वे मूर्खाः न जानन्ति तावत्, अहमेव पण्डित ज्ञानी अस्मि। तथा विचिन्त्य वक्तव्यं
ना। दूसरे क्या सोचेंगे, जब तक यह विचार होगा तब तक भाषा में विकास नहीं होगा, नहीं बोल पाएंगे। अतः शुद्धम वा अशुद्धम वा आरम्भस्य अहम तदेव वारं वारं वदामि यत् यदा अहं पश्यामि यत् अनुभव कथनं यदा अहं लिखितवान् आसम् तस्मिन् दोषाः सन्ति, किन्तु दोषाः न भविष्यति चेत् कथं ज्ञानं भविष्यति यत् आरम्भिककालस्य छात्रः। दोषाः तु भविष्यति एव, इदानीमपि भवति, तदपि वदामि। ये विचक्षणाः विद्वांसाः सन्ति ते पश्यन्ति, ते जानन्ति यत् कुत्र दोषः भवत्। यतो ही अहम वदामि तदा तू अपने ऊपर तो ध्यान देकर के नहीं अपना सुन सकते हैं ना। अनन्तरं यदि किमपि शृणोमि स्वस्य भाषणं यदि रिकार्डेड अस्ति तदैव ज्ञातुं शक्नोति यत् अत्र त्रुटिः अभवत्। वदनसमये कोऽपि न जानाति किम् उक्तवान् अहं, सम्यक् वा असम्यक् वा। अतः एतत् सर्वं विस्मृत्य अन्तिमरूपेण प्रदीप महोदय किमपि वक्तुम् इच्छति वा? मम इदानीं घट्यां सङ्गणकस्य 7:50 AM भवति, अतः समस्या नास्ति, कक्षायाः आरम्भः। प्रदीप महोदय किमपि वदिष्यति अथवा? आम् आचार्य, मैंने बोल दिया ना। न हस्तम् उत्थापितवान्, अतः अहं चिन्तितवान् किमपि वक्तुम् इच्छति। अस्तु, पहले ही अहं वदामि महोदय। अस्तु, भवती वदतु, अनन्तरं शान्तिमन्त्रम् अन्यः कश्चित् करिष्यति। महोदय एवं वदति न न न न न इति श्रुत्वा आनन्दः आगतः। न न न स्वाति महोदय। अंगं गलितं फलितं मुंडं दशनविहीनं जातं तुंडं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चति आशापिण्डम्। शोभनम्, उत्तमम्। एकस्मिन् दिवसे अहं चिन्तयामि यत् एकं स्तोत्राणां सत्रं भवेत्। तस्मिन् सर्वे एकं स्तोत्रं स्मरणं कृत्वा द्वितीयं कस्य स्तोत्रस्य पाठं करिष्यन्ति तस्य मह्यं प्रेषयन्तु टेक्स्ट न, येन अहं प्रदर्शयिष्यामि, तर्हि अन्ये अपि ये सन्ति दृष्ट्वा पठित्वा लाभं स्वीकरिष्यन्ति। इतोपि भवन्तः अपि तस्मिन् दिवसे सज्जतां कृत्वा आगच्छन्तु। येन किं भविष्यति, स्तोत्रस्य यस्य कस्यापि स्तोत्रस्य न, तत्र बहूनि स्तोत्राणि सन्ति, तु भवन्तः तस्मिन् सन्दर्भे सज्जतां कृत्वा आगन्तुं शक्नुवन्ति। अर्थं वदति स्म स्वाति महोदय। यदि अस्माकम् अङ्गं गलितम् आसीत्, मुण्डमपि केशमपि पलितं श्वेतं जातः, तुण्डमपि अस्माकं मुखे अपि दन्तः न आसीत्, दशनविहीनं तुण्डे मुखे दन्तः न आसीत्, तर्हि वृद्धः जातः, तर्हि वृद्धः दण्डेन आगच्छति, तर्हि अस्माकम् आशा न गच्छति, आशा न मुञ्चति इति सुभाषितस्य अर्थः अस्ति। अस्तु, शोभनं। तर्हि इदानीं शान्तिमन्त्रं करिष्यति अर्पिता मण्डल महोदये। महोदय, सर्वे भवन्तु सुखिनः, एतत् करोमि न भिन्नं करोमि। भिन्नम् इच्छति चेत् भिन्नं करोतु। अस्तु, तर्हि केनोपनिषदि एकः मन्त्रः शान्तिपाठः श्रावयामि। अस्तु। हरिः ॐ आप्यायन्तु ममाङ्गानि मां प्राणश्चक्षुश्रोत्रमथो बलिन्द्रियाणि च सर्वाणि सर्वं ब्रह्म उपनिषदं माहं ब्रह्म निराकुर्यां मा ब्रह्म निराकरोतु।
त्वनिराकरणमस्तु तदात्मनिरते उपनिषत्सु धर्मास्ते मयि सन्तु ते मयि सन्तु ॐ शान्ति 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 हरि ओम श्री गुरुभ्यो नमः।